श्री वाराही लक्ष्मी मंत्र। ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं नमः। नमो भगवती वार्ताळि वार्ताळि वाराहि वाराहि वराहमुखी वराहमुखी अंधे अंधिनि नमः। रुन्धे रुन्धिनि नमः। जम्भे जम्भिनि नमः। मोहे मोहिनि नमः। स्तंभे स्तंभिनि नमः। सर्वदुष्टप्रदुष्टानां सर्ववाक्सिद्धचक्षुर्मुखगति जिह्वां स्तंभनं कुरु कुरु शीघ्रं वश्यं कुरु कुरु शीघ्रं कनकधन आवाहयामि। ॐ ऐं ग्लौं टह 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 टह। ॐ श्रीं लक्ष्मीं पादौ मम शिरसे स्पर्शयामि। ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं नमः। नमो भगवती वार्ताळि वार्ताळि वाराहि वाराहि वराहमुखी वराहमुखी अंधे अंधिनि नमः। रुन्धे रुन्धिनि नमः। जम्भे जम्भिनि नमः। मोहे मोहिनि नमः। स्तंभे स्तंभिनि नमः। सर्वदुष्टप्रदुष्टानां सर्ववाक्सिद्धचक्षुर्मुखगति जिह्वां स्तंभनं कुरु कुरु शीघ्रं वश्यं कुरु कुरु शीघ्रं कनकधन आवाहयामि। ॐ ऐं ग्लौं टह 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 टह। ॐ श्रीं लक्ष्मीं पादौ मम शिरसे स्पर्शयामि। ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं नमः। नमो भगवती वार्ताळि वार्ताळि वाराहि वाराहि वराहमुखी वराहमुखी अंधे अंधिनि नमः। रुन्धे रुन्धिनि नमः। जम्भे जम्भिनि नमः। मोहे मोहिनि नमः। स्तंभे स्तंभिनि नमः। सर्वदुष्टप्रदुष्टानां सर्ववाक्सिद्धचक्षुर्मुखगति जिह्वां स्तंभनं कुरु कुरु शीघ्रं वश्यं कुरु कुरु शीघ्रं कनकधन आवाहयामि। ॐ ऐं ग्लौं टह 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 टह। ॐ श्रीं लक्ष्मीं पादौ मम शिरसे स्पर्शयामि।